वरदमूर्ति श्रीमन्महागणाधिपतये नमः। श्री सरस्वत्यै नमः। हरिः ओम्। अस्य श्री विश्वावसु नाम संवत्सरस्य दक्षिणायणे हेमंत ऋतौ पौषमासे शुक्लपक्षे अद्य सप्तम्यां तिथौ वासराद्वासरस्तु मंदवासरे अद्य दिवसनक्षत्रे उत्तराभाद्रपदा नक्षत्रे महानक्षत्रे मूलानक्षत्रे धनस्थिते श्रीसूर्ये मीनस्थिते चंद्रे कर्कस्थिते देवगुरो मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु व्यतिपातनामयोगे वणिजनामकरणे एवं गुणविशेषणे विशिष्टायां शुभतिथौ तिथेश्च संयमाप्नोति वारादायुषवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गः फलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।